तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनमविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकं शिवं शेवे देवी अपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणे विधूतान्तर्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमला मकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्यापरिणतिः यदा दत्ते दोषान् गुणमखिलमभ्यः तव स्वादिष्ठाने हुतवहमतिष्ठाय निरतं तमीडे संवत्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्ना भरणपरिणद्देन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्